वीरः हनूमान् अशोकवनविध्वंसः। हनूमान् सीतायाः पादौ भक्त्या आदरेण च पश्यन् मृदुभिः वचनैः उक्तवान्, मातः सीतादेवी खलु भवती? भवतीम् एव अन्विष्यन् आगतः श्रीरामस्य दूतः अस्मि अहम्। रामः कुशली, लक्ष्मणः अपि कुशली। कुशलवार्ता नमस्काराश्च निवेदनीयाः इति लक्ष्मणः मां सूचितवान् अस्ति इति। रामलक्ष्मणयोः नाम्नः श्रवणात् सीता आनन्दातिशयेन उद्रिक्ता जाता, किन्तु मन्दं पदं स्थापयन्तम् अग्रे आगच्छन्तं हनूमन्तं दृष्टवत्याः तस्याः सन्देहः, एषः कपिरूपेण आगतः रावणः एव स्यात् इति। एवं चिन्तयन्त्याः तस्याः पादौ कम्पेते सा शक्तिहीना इव भूमौ पतितवती। सीतायाः मनसि उत्पन्नं विचारं भीतिं च सूक्ष्मग्राही हनुमान् ज्ञातवान् एव। सः सीतां पुनरपि नमस्कृत्य मौनं स्थितवान्। तदा सीता तम् अपश्यन्ती दीर्घं निश्वसती उक्तवती, यदि भवान् रावणः स्यात् तर्हि एवं रूपान्तरेण आगमनं न शोभावहम्। जनस्थाने प्रवृत्तां वञ्चनाम् अहं सम्यक् स्मरामि। अतः इदानीं पुनः वञ्चिता न भवामि। यदि भवान् रामदूतः स्यात् तर्हि रामस्य अङ्गानि वर्णयतु, तस्य गुणविशेषान् निरूपयतु च इति। हनूमान् सीतायाः मनसि जातं विचारकोलाहलं जानन् रामेण दत्तं मुद्राङ्गुलीयकं सीतायै अर्पितवान्। मयि विशेषविश्वासं प्रकटयन् रामः एतत् मम हस्ते निक्षिप्तवान् आसीत् इति निवेदितवान् च। अनन्तरं लङ्कां प्रति कथम् आगतम् इत्यपि निरूपितवान् सः। एतत् सर्वं शृण्वत्याः सीतायाः आतङ्कः निवृत्तः। सा समाधानचित्ता सती हनूमता उक्तं समग्रं कुतूहलेन श्रुतवती। रामसुग्रीवयोः सख्यं, वालिवधम्, अन्वेषणप्रयत्नारम्भं, समुद्रलङ्घनं, लङ्कायां कृतम् अन्वेषणं च विस्तरेण निवेदितवान् हनूमान्। सीता तत् आसक्त्या श्रुतवती, मुद्राङ्गुलीयकं पुनः पुनः पश्यति। सर्वं निवेद्य हनूमान् सीताम् उक्तवान्, मातः, मयि भवत्याः विश्वासः उत्पन्नः इति ज्ञात्वा अहं नितरां सन्तुष्टः अस्मि। इतः परं मया अत्र किं करणीयं? भवत्या यत् आदिश्यते तत् कृत्वा अविलम्बेन किष्किन्धां प्रतिगमिष्यामि अहम्। भवद्दर्शनवार्तायाः श्रवणे कुतूहलिनः वानराः सुग्रीवादयः रामलक्ष्मणौ च मया त्वरया द्रष्टव्याः खलु इति। तदा सीता उक्तवती, आञ्जनेय, अपारं समुद्रम् उल्लङ्घितवतः राक्षसानां दृष्टिपातात् आत्मानं रक्षितवतः भवतः धैर्यं, साहसं, प्रज्ञा, पराक्रमः, विवेकः च नितरां श्लाघ्याः एव। इतः परं भवता अत्र करणीयं किमपि नास्ति। रावणेन दत्तः अवधिः समाप्तप्रायः इति रामः निवेदनीयः भवता। अतः तदभ्यन्तरे तेन अत्र आगत्य अहं रक्षणीया। रावणस्य अनुजः विभीषणः सज्जनः इति श्रूयते। परस्त्रियः अपहरणं कुलनाशाय इति तेन रावणः बोधितः इत्यपि श्रूयते। विभीषणस्य पुत्री नला एतं विषयं मां निवेदितवती। सा माम् उक्तवती यत् मातुः सूचनायाः अनुगुणं मया अत्र आगत्यं निवेदितम् इति। एतादृशाः सन्ति इत्यतः एव अहम् एतावत्पर्यन्तं प्राणान् धृतवती अस्मि इति। एतादृशे कष्टकाले सहानुभूतिं प्रदर्शयन्तः जनाः अत्र सन्ति इति तु महते सन्तोषाय। इतोऽपि कानिचन दिनानि एवम् एव धैर्येण तिष्ठतु। मम मुखात् वार्तां श्रुत्वा रामः वानरैः भल्लूकैः च सह अत्र आगमिष्यति।
अथवा अन्यत् अपि कर्तुं शक्यते। भवती मम स्कन्धे उपविशतु, अहं लीलया भवतीं रामसमीपं नेष्यामि। एवं कृतं चेत् अल्पे एव काले रामदर्शनं भविष्यति इति उक्तवान् हनूमान्। किम् उक्तं भवता? एतादृशः अल्पशरीरी भवान् माम् उन्नीय समुद्रलङ्घनं करिष्यति वा? अविवेकी भवान्, आकारसदृशी प्रज्ञा भवतः इति मन्दहासपूर्वकम् उक्तवती सीता। मम सामर्थ्यातिशयविषये सीतायाः सन्देहः इति आलोच्य हनूमान् स्वस्य स्वरूपं दर्शयितुम् इच्छन् द्वित्राणि पदानि पृष्ठतः गत्वा आत्मानं वर्धितवान्। महोन्नतम् उग्रं च रूपं दृष्ट्वा आश्चर्यचकिता अभवत् सीता। हनूमतः सामर्थ्यम् ऊहातीतम् इति ज्ञातवती सा। अम्ब, यदि मम सामर्थ्यम् अल्पं स्यात् तर्हि अहं कथं वा अत्र आगन्तुं शक्नुयाम्? अतः अलं सन्देहेन मम स्कन्धे उपविशतु। किष्किन्धां नेष्यामि भवतीम्। रामलक्ष्मणयोः दुःखम् अपनयतु भवती इति उक्तवान् हनूमान्। आञ्जनेय, भवतः सामर्थ्यातिशयः प्रत्यक्षं दृष्टः मया। अविलम्बेन अहं रामेण मेलनीया इति भवतः आशयम् अपि अवगच्छामि अहम्। तथापि अहम् इदानीं भवता सह न आगच्छामि। मां नयन्तं भवन्तं दृष्ट्वा राक्षसाः हठात् आक्रमणं कुर्युः। युद्धरतस्य भवतः स्कन्धात् यदि अहं समुद्रे पतेयं तर्हि समग्रः श्रमः व्यर्थः स्यात्। अथवा अहं रामसान्निध्यं प्राप्तवती इत्येव भावयाम, तदापि शत्रोः रावणस्य पीडा स्यात् एव। यावत् शत्रुः निर्दयं न दण्ड्यते तावत् न शान्तिः। अतः शत्रुदमनं कृत्वा एव रामः मां नयतु। अन्यच्च परपुरुषस्पर्शः पतिव्रतायाः निषिद्धः। पतिव्रता धर्मं जानति, अहं नियमभङ्गं कर्तुं न इच्छामि। अपरञ्च यदि भवान् मां नयेत् तर्हि तत् रामस्य पराक्रमस्य अपमानकरं स्यात्। धीरः कश्चित् अन्यस्य अनुग्रहात् फलं प्राप्तुं न इच्छति। अतः रामस्य अत्र आगमनम् एव वरम् इति उक्तवती सीता। अम्बा, भवत्याः युक्तम् एव उक्तम्। फलाफलम् अविचिन्त्य मया उपायः चिन्तितः आसीत्। क्षन्तव्यः अहम्। अहं भवतीं दृष्टवान् इत्येतत् प्रमाणीकर्तुं मया किमपि प्रदर्शनीयं भवेत् खलु। अतः अभिज्ञानार्थं किमपि ददातु, तत् रामाय प्रदर्शयिष्यामि इति उक्तवान् हनूमान्। तदा सीता उक्तवती, अहं पूर्वं प्रवृत्तां काचित् घटनां वदामि। तां घटनां रामं निवेदयतु। पूर्वं गङ्गातीरे चित्रकूटपर्वतस्य ईशान्यदिशि आश्रमे कदाचित् रामः मम पादम् उपधानीकृत्य शयनं कृतवान् आसीत्। तदा मम रूपात् आकृष्टः इन्द्रपुत्रः जयन्तः काकरूपेण आगत्य मां व्रणिताम् अकरोत्। मम रक्तात् रामः आर्द्रः सन् जागरितः अभवत्। सः कोपेन दर्भं ब्रह्मास्त्रमन्त्रेण अभिमन्त्र्य काकम् उद्दिश्य प्रयुक्तवान्। दर्भास्त्रेण अनुधाव्यमानः इन्द्रपुत्रः जयन्तः सर्वेषु लोकेषु अधावत्, किन्तु कुत्रापि आश्रयम् अप्राप्नुवन् अन्ते रामम् एव शरणम् अगच्छत्। ब्रह्मास्त्रं व्यर्थं भवितुं नार्हति इत्यतः रामः तेन जयन्तस्य एकं नेत्रम् अहरत्। जयन्तः स्वलोकम् अगच्छत्। एवं दर्भमात्रेण एव शत्रुनाशनं कर्तुं समर्थः रामः इतोपि मम कष्टस्य निवारणे कुतो वा उद्युक्तः न जातः। तेन रावणः कुतो वा इतोपि न मारितः इति मम चिन्ता इति। अम्बा, भवती कुत्र अस्ति इत्येव अद्यावधि न ज्ञातम् आसीत्। अन्यच्च भवत्याः वियोगतः रामस्य सामर्थ्यं मलिनं जातम् आसीत्।
किन्तु इतः परं चिन्ता करणीया नास्ति। मम मुखात् वार्तां श्रुत्वा विकसितवदनः रामः द्विगुणितेन उत्साहेन अत्र आगत्य शत्रुं रावणं लीलया संहरिष्यति। दुःखमयानि दिनानि गतानि, इतः परं सन्तोषमयानि दिनानि आगमिष्यन्ति। अतः भवत्या दुःखितया न भवितव्यम्। रामदर्शनकालः अनतिदूरे एव अस्ति इति सान्त्वनवचनानि उक्तवान् हनुमान्। आञ्जनेय, धैर्यं धर्तुं प्रयत्नं करिष्यामि। मत्परतया भवान् एव रामं साष्टाङ्गं प्रणमतु। लक्ष्मणं मम कुशलवार्तां निवेदयतु। लक्ष्मणः सज्जनः, राज्यसुखं परित्यज्य अग्रजम् अनुसृतवान् सः। तस्य हितवचनं मया धिक्कृतं यत् तस्य घोरः परिणामः प्राप्तः मया। न जाने तस्य दर्शनं कदा भवेत् इति वदन्ती सीता आञ्चलेन बद्धं चूडामणिं हनूमतः हस्ते स्थापितवती। चूडामणिं नेत्राभ्यां स्पृष्ट्वा महता सन्तोषेण सीतां सप्रदक्षिणं नमस्कृतवान् हनूमान्। गमनार्थम् अनुज्ञादानेन अहम् अनुग्रहणीयः इति उक्तवान् च। आञ्जनेय, चूडामणिदर्शनतः रामः मां मातरं पितरं च स्मृत्वा अश्रूणि स्रावयेत्। तत्सन्दर्भे भवता सान्त्वनवचनानि वक्तव्यानि। इतः परं सर्वं भवन्तम् आधारीकृत्य तिष्ठति। मम एतत् कष्टम् अविलम्बेन यथा अपगच्छेत् तथा उपायं करोतु। आर्यं सुग्रीवं तन्मन्त्रिगणं वानरप्रमुखान् च मम नमस्कारान् निवेदयतु इति उक्तवती सीता। हनुमान् अङ्गीकारपूर्वकं शिरः चालितवान्। अत्रान्तरे कञ्चित् सन्देहं प्राप्य सीता पृष्टवती, आञ्जनेय, भवान् तु समुद्रम् उल्लङ्घ्य अत्र आगतः, किन्तु रामलक्ष्मणौ वानरसेना वा एतं समुद्रं कथम् उल्लङ्घयेयुः? रावणस्य संहारः रामेण कर्तुं शक्यः वा? रावणं भवान् संहर्तुं शक्नुयात्, तदा तु रामस्य अपकीर्तिः भवेत् खलु इति। देवी, अस्थाने सन्देहः भवत्याः। किष्किन्धाधिपतिः सुग्रीवः सामान्यः इति मा भावयतु कृपया। सुग्रीवसेनायां मादृशाः बहवः सन्ति। ते भवत्याः अन्वेषणार्थं विभिन्नासु दिशासु गताः। वयं केचन दक्षिणदिशि आगताः। तेषु अहम् एकः एव समुद्रलङ्घनं कृतवान्। मया एव लङ्घितस्य एतस्य समुद्रस्य लङ्घनं न कष्टकरम्। यदि वानरवीराः सर्वे सम्भूय आगच्छेयुः तर्हि एषा लङ्का नामावशिष्टा भवेत्। अतः भवती चिन्ताक्रान्ता मा भवतु। जयः अस्माकम् एव भविष्यति इति धैर्यवचनानि उक्त्वा हनुमान् सीतायाः अनुज्ञां प्राप्य ततः प्रस्थितवान्। किञ्चित् दूरं गमनानन्तरं सः चिन्तितवान्, मया अन्यदपि कार्यं कृत्वा एव इतः प्रतिगन्तव्यम्। राक्षसानां सामर्थ्यं कियत्, लङ्कायाः सेनासामर्थ्यं कियत्, तेषां युद्धतन्त्राणि कानि इत्यादीनि ज्ञात्वा एव मया इतः निर्गन्तव्यम्। अन्यच्च केन मारिताः चेदेव एते राक्षसाः भीतिं प्राप्नुयुः। अतः अल्पं शौर्यं प्रदर्श्य राक्षसाः कथमपि युद्धार्थं प्रेरणीयाः इति। अशोकवनम् एतत् सुन्दरम् अस्ति। एतत् वनं श्रद्धया पालितं दृश्यते। अतः एतत् रावणस्य प्रियं स्यात् एव। प्रियस्य वस्तुनः ध्वंसात् सर्वे कोपं प्राप्नुवन्ति। अतः एतत् अशोकवनं ध्वंसयामि। तेन क्रुद्धः रावणः युद्धार्थं राक्षसान् प्रेषयिष्यति। तैः सह युद्धं कृत्वा अनुभवं प्राप्य मम सामर्थ्यम् अपि किञ्चित् प्रदर्श्य इतः निर्गन्तव्यम् इति निश्चितवान् हनुमान्। अनन्तरं सः अशोकवनस्य ध्वंसम् आरब्धवान्। वृक्षाः तेन पातिताः, रमणीयाः कासाराः कुलुशीकृताः,
कासारशिलाः उत्पाटिताः, क्रीडापर्वतस्य शिखराणि मर्दितानि, लतागुल्मादयः उन्मूलिताः, अल्पे एव काले अशोकवनम् उद्ध्वंसं जातम्। वृक्षम् आश्रितवन्तः पक्षिणः कलरवं कुर्वन्तः इतस्ततः धावितवन्तः। पक्षिणाम् आर्तस्वरः दिशासु प्रतिध्वनिताः। झञ्झावातेन उद्ध्वस्तम् एव दृश्यते स्म तत् वनम्। अशोकवनम् इदानीं शोकजनकं जातम् आसीत्। एवम् उत्पातम् उत्पद्य हनुमान् अशोकवनस्य महाद्वारस्य पार्श्वे भित्तेः उपरि उपविश्य तदा तदा वीरगर्जनं कुर्वन् राक्षसानाम् आगमनं प्रतीक्षमाणः उपविष्टवान्। वृक्षभङ्गशब्दः, पक्षिणाम् आर्तनादश्च राक्षसीभिः श्रुतः। ताः झटिति निद्रातः उत्थाय किं प्रवर्तमानम् अस्ति इति आश्चर्येण भीत्या च दृष्टवत्यः। वननाश्ये मग्नः भीमकायः हनुमान् दृष्टः ताभिः। राक्षस्यः मां पश्यन्त्यः सन्ति इति ज्ञात्वा हनुमान् स्वस्य शरीरं पुनरपि वर्धितवान्। ताः राक्षस्यः सीतायाः समीपं गत्वा, कः सः, कुतः आगतः, केन प्रेषितः, किमर्थम् अत्र आगतः, भवत्या सह तेन वार्तालापः कृतः इति काश्चन वदन्ति, किम् उक्तं तेन, भीतिः मास्तु, वस्तुस्थितिं यथावत् वदतु इति उक्तवत्यः। राक्षसाः एव खलु कामरूपिणः, राक्षसानां व्यवहारम् अहं कथं ज्ञातुं शक्नोमि। राक्षसस्य एव कस्यचित् दौष्ट्यं स्यात् एतत्, अन्यस्य स्यात् चेदपि तद् भवत्यः एव ज्ञातुं शक्नुवन्ति, न तु अहम्। भुजङ्गः एव भुजङ्गगतिं जानाति, तं दृष्ट्वा अहम् अपि भीता अस्मि। कः सः, कुतः आगतः, ज्ञात्वा वदन्तु भवत्यः इति राक्षसीः उक्तवती सीता। हनूमतः व्यवहारं दृष्ट्वा राक्षस्यः नितरां भीताः। सीतायाः रक्षणार्थं काश्चन स्थितवत्यः, अन्याः धावन्त्यः रावणसमीपं गतवत्यः, अन्याः काश्चन आक्रन्दनं कृतवत्यः, राक्षसवीरान् आह्वातुं गतवत्यः। रावणसमीपं गताः कम्पमानाः रावणं साष्टाङ्गं नमस्कृत्य, प्रभो, महाबलशाली कश्चित् अशोकवनस्य ध्वंसं कुर्वन् अस्ति, सः सीतया सह वार्तालापं कृतवान् इति काश्चन वदन्ति। सः कः इति न जानामि इति सीता वदति। वानररूपः सः कः इति वयम् अपि न जानीमः। इन्द्रेण कुबेरेण वा प्रेषितः अपि भवितुम् अर्हति सः। एतावत्तु निश्चितं यत् सः सामान्यः तु न इति। भवतः प्रियम् अशोकवनं नाशयतः तस्य महत् धैर्यं स्यात् एव। भवता सः कठोरं दण्डनीयः, अन्यथा सः लङ्कानगर्याः नाशने उद्युक्तः भवेत् इति अनुवर्तते।